अभिवादये। अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। जम्मू-कश्मीरे निर्वाचनपराः प्रक्रियादयः तीव्रीभूताः। अमितशाहः अद्य राज्ये भाजपा संकल्पपत्रं प्रकाशयेत्। तावत् दलेन द्वितीयचरणस्य निर्वाचनाय विशिष्टप्रचारकाणां सूचीं प्रकाशितवान्। पश्चिम बंगाल राज्यपालेन दुष्कर्मरोधि विधेयकेन सह विशेष प्रतिवेदनस्य न प्रेषणार्थं मुख्यमन्त्रिपदासीना ममता बैनर्जी इत्यसौ भर्त्सिता। न्यूनतां गोपयितुं जनेषु सम्भ्रमं च उत्पादयितुं तेन ममता बैनर्जी इत्यसौ तर्जिता अपि। प्रधानमंत्री नरेंद्र मोदी अद्य जल संचय जन सहभाग पदक्षेपस्य शुभारम्भावसरे आयोज्यमानं कार्यक्रमं सम्बोधयेत्। एतस्य पदक्षेपस्य लक्ष्यं तावत् सकले अपि गुजरात राज्ये प्रायः 88,420,000 वृष्टिजल संचयन संरचनानां निर्माणमस्ति। देशस्य अनेक राज्येषु अतिवृष्टिमालक्ष्य ख्यापितं गता सञ्चेतना। उत्तराखण्ड पूर्ववर्ति राजस्थानाभ्यः नारंगवर्णपरा अथ गुजरात राज्ये पीतवर्णपरा सञ्चेतना अस्ति ख्यापितं गता। जनाः तत्र तत्र भवेयुः जागरूकाः इति परामर्शविशेषः अपि ख्यापितं गतः। क्रीडा वार्तायां पेरिस पैरालम्पिक प्रतियोगिता इत्यत्र एथलेटिक्स पावर्ड लिफ्टिंग इत्येतयोः स्पर्धयोः भारतस्य सामर्थ्यम् अद्य स्यात् दृष्टिङ्गतम्। कपिल परमार इत्येतेन तावत् ह्यः जूडो क्रीडायां भारताय प्रापितं कांस्यपदकम्। भारतेन साम्प्रतं यावत् जितानि 25 पदकानि। अन्ते तावत् 20 वर्षाभ्यन्तरे विश्व मल्ल क्रीडा प्रतियोगिता क्रमे भारतस्य ज्योति बेरवाल इत्येतया जितं स्वर्णपदकम् अथ कोमल सृष्टिभ्यां कांस्यपदकं स्वायत्तीकृतम्। इदानीं वार्ताः विस्तरेण। जम्मू-कश्मीरे निर्वाचनपराः प्रक्रियादयः तीव्रीभूताः। तावत् भाजपेति दलस्य वरिष्ठः नेता अथ केन्द्रीय गृह सहकारिता मन्त्री अमितशाहः अद्य जम्मू-कश्मीरं गच्छेत्। सः तत्र जम्मू-कश्मीरे भारतीय जनता पार्टी इत्येतस्य निर्वाचनाभियानस्य शुभारम्भं कुर्यात्। सममेव अमितशाहः भाजपेति दलस्य घोषणापत्रमपि तत्र प्रकाशयेत्। ध्येयं यत् जम्मू-कश्मीरे सेप्टेम्बर् मासस्य 18 दिनाङ्के प्रथमचरणात्मकं मतदानं भविष्यति। पश्चिम बंगाल राज्यपालेन दुष्कर्मरोधि विधेयकेन सह विशेष प्रतिवेदनस्य न प्रेषणार्थं मुख्यमन्त्रिपदासीना ममता बैनर्जी इत्यसौ भर्त्सिता। न्यूनतां गोपायितुं जनेषु सम्भ्रमं च उत्पादयितुं तेन ममता बैनर्जी इत्यसौ तर्जिता। अवधातव्यं तथ्यम् एतद् यत् नियमानुगुणं विधेयकाभ्युपगमपरस्य निर्णयस्य पूर्वं विशेष प्रतिवेदनं तावत् राज्यपालाय प्रेष्यते इति। एवमेव बहुधा पश्चिम बंगाल प्रशासनेन विहितमस्ति, परं जनसमक्षम् एतदेव उच्यते यत् राजभवने विधेयकार्थं स्वीकृतिः न दीयते इति। प्रधानमंत्री नरेंद्र मोदी अद्य दृश्यश्रव्य तन्त्रमाध्यमेन सूरतनगरे आयोजयिष्यमाणस्य जलसञ्चय जनभागीदारी पहल इत्येतस्य शुभारम्भकार्यक्रमं सम्बोधयेत्। एतस्य उपक्रमस्य उद्देश्यं सामुदायिकसहभागितायै अथ स्वामित्वाय बलप्रदानपुरस्सरं जलसंरक्षणम् अस्ति, यद्धि समग्रसमाजस्य समग्रप्रशासनस्य च दृष्टिकोणपुरस्सरं सञ्चालितमस्ति। एतस्य उपक्रमस्य लक्ष्यं सम्पूर्णे अपि गुजरातराज्ये प्रायः 88,420,000 वर्षाजलसञ्चयन संरचनानां निर्माणमस्ति। प्रधानमंत्री नरेंद्र मोदी गतदिने सिंगापुरदेशे स्वीयसमकक्षं लॉरेंस वांग इत्येतं मिलितवान्। तत्र संसद्भवने प्रधानमन्त्रिणः मोदिनः औपचारिकं स्वागतं जातम्। प्रतिनिधिमण्डलसहितं देशद्वयस्य नेतारौ विविधेषु विषयेषु चर्चाम् अकुरुताम्। प्रधानमंत्री मोदी सिंगापुरदेशस्य पञ्चमाधिकारिकयात्रायाम् अस्ति, अथ च प्रधानमन्त्रिणः लॉरेंस वांग इत्यनेन सह सिंगापुरे एतत् प्रथमं तदीयम् औपचारिकं मेलनम् आसीत्।
प्रधानमंत्री मोदी सिंगापुरदेशं विकासशीलदेशेभ्यः प्रेरणारूपं संसूचितवान्। तत्रैव देशयोः मिथः मन्त्रिस्तरे प्रतिक्षेत्रं सहयोगसंवर्धनपरः संकल्पः समनुष्ठितः। भाजपेति दलस्य अध्यक्षः अथ केन्द्रीय स्वास्थ्य परिवार कल्याण मन्त्री जेपी नड्डा अद्य प्रभृति बिहार राज्यस्य द्विदिवसीयं प्रवासं कुर्यात्। असौ तत्र आगामि बिहार विधानसभा निर्वाचनस्य सज्जतायै पटना इत्यत्र भाजपा नेतृभिः दलीय कार्यकर्तृभिः च सह उपवेशनं कुर्यात्। जेपी नड्डा इंदिरा गान्ध्यायुर्विज्ञान संस्थाने एकस्य नूतन सुविधा केन्द्रस्य उद्घाटनमपि कुर्यात्। तदीये द्विदिवसीये प्रवासे स्वास्थ्यसेवायाः आधारभूत संरचनापराः अथ दलस्य रणनीति केन्द्रिताः अनेके प्रमुखाः कार्यक्रमाः सम्मिलिताः सन्ति। जेपी नड्डा जवाहरलाल नेहरू मेडिकल कॉलेज इत्यत्र एकस्य छात्रावासस्य उद्घाटनं कर्तुं भागलपुरमपि गच्छेत्। CII इति भारतीयोद्योग परिसंघः अद्य प्रभृति नवदिल्ल्याम् इंडिया मेडिटेरेनियन बिजनेस कॉन्क्लेव इत्येतस्य आयोजनं कुर्वन् अस्ति। संगोष्ठीम् इमां विदेशमन्त्री डॉक्टर एस जयशंकरः सम्बोधयेत्। एतस्यां संगोष्ठ्यां प्रशासनम्, उद्योग जगत्, थिंक टैंक इति चिन्तकाः, शोध संघटनानि, विभिन्न हितधारकाः सम्मिलिताः स्युः। संगोष्ठ्यां व्यापारावसर संवर्धनाय, संबंध दृढीकरणाय च महत्वपूर्णेषु प्रकरणेषु विमर्शः भवेत्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः गतदिने शिक्षकदिवसम् उपलक्ष्य नवदिल्लीस्थिते विज्ञानभवने आयोजिते कार्यक्रमे सहभागितां समाचरितवती। अत्रान्तरे राष्ट्रपतिना सम्पूर्णदेशतः चितेभ्यः आहत्य 82 शिक्षकेभ्यः ऐषमः राष्ट्रियशिक्षकपुरस्कारान् प्रदत्तवती। ध्येयं यत् ऐषमः शिक्षकपुरस्कारप्राप्तकर्तृषु 50 शिक्षकाः विद्यालयीय शिक्षया अथ साक्षरता विभागेन सम्बद्धाः आसन्। तावत् 16 शिक्षकाः उच्चशिक्षा विभागतः अथ 16 कौशलविकासोद्यमिता मन्त्रालयेन सम्बद्धाः आसन्। अत्र कार्यक्रमं सम्बोधयन्ती राष्ट्रपतिवर्या उक्तवती यत् छात्रेभ्यः तादृशी शिक्षा प्रदातव्या येन ते महिलानां सम्मानं कुर्वन्तु। शिक्षणकार्यं नैव केवलम् आजीविका साधनमात्रं, प्रत्युत मानवनिर्माणस्य पवित्राभियानं हि अस्ति एतत् इत्यपि राष्ट्रपतिवर्या उक्तवती। महिला सशक्तिकरण की दिशा में आगे बढ़ रहे हैं। किसी भी समाज के विकास का एक महत्वपूर्ण मानक वहाँ की महिलाओं की स्थिति है। इसके लिए आवश्यक है सही शिक्षा। अभिभावकों के साथ साथ शिक्षकों की ये जिम्मेदारी है कि वे बच्चों की ऐसी शिक्षा दे कि वे सदैव महिलाओं की गरिमा के अनुकूल आचरण करें। महिला सम्मान की बात केवल शब्दों में नहीं है, बल्कि व्यवहार में भी होना चाहिए। अत्रान्तरे संस्कृत क्षेत्रे कृतम् अद्भुतं योगदानम् उद्दिश्य उच्चशिक्षा विभागेन सम्बद्धः प्रोफेसर नीलाभ तिवारी इत्येषः अथ विद्यालयीया शिक्षिका डॉक्टर आशा रानी इत्येषा अपि राष्ट्रिय शिक्षक पुरस्कारेण सम्मानितं गते। मैं चाहती हूँ कि संस्कृत शिक्षण का प्रचार प्रसार हो। इसके लिए मैं स्वयं प्रयास कर रही हूँ और मैं लोगों से आग्रह करती हूँ कि संस्कृत शिक्षण को बढ़ावा दें और इसे नैतिक शिक्षा का आधार बनाकर जन जन तक पहुँचाएं। संस्कृत शिक्षणे संलग्न भूत्वा सर्वे संस्कारस्य निर्माणं कर्तुं समर्था भविष्यति। संस्कृत सर्वेषां कृते आवश्यकम् अस्ति। संस्कृते भारतस्य एकता निहितमस्ति। भारतस्य संस्कारः संस्कृति संस्कृतभाषायां निहितमस्ति। सर्वेषां भारतीयानां कृते संस्कृत अध्ययनम् आवश्यकम् अस्ति। जयतु संस्कृतं, जयतु भारतम्। शिक्षक दिवसस्य अवसरे ह्यः दिल्ल्याः हंसराज महाविद्यालये द्वितीयस्य महर्षि दयानंद स्मारक व्याख्यान समारोहस्य आयोजनं सञ्जातम्, यत्र लोकसभाध्यक्षेण ओम बिर्ला इत्येतेन भारतीय ज्ञानपरम्परायां गुरुमहत्वविषये सम्बोधनं विहितम्। स्वीये सम्बोधने असौ अवदत् यत् विज्ञानस्य प्रविधेः स्वास्थ्यस्य वा क्षेत्रं स्यात्, बृहतां समवायानां मुख्यकार्यपालकाः वा स्युः। देशे विदेशेषु च अधिकाधिकसम्मानितेषु पदेषु भारतीयप्रतिभाः आलक्ष्यन्ते इति।
शिक्षकदिवसावसरे तेन महाविद्यालयीयाः उत्कृष्टाः शिक्षकाः सम्मानिताः अपि। लोकसभाध्यक्षं समेत्य तत्रत्ये कार्यक्रमे लोकसभासांसदः नवीन जिन्दल् इत्यसौ अपि उपस्थितः आसीत्। लोकसभाध्यक्षेण तावत् भारतीयज्ञानपरम्परायां गुरोः महत्त्वविषये विस्तरेण उपस्थापिताः सर्वे प्रबोधिताः। अच्छा गुरु हमेशा अपने सामर्थ्य में जो भी उसके पास है वह अपने विद्यार्थी के लिए समर्पित करता है। दुनिया के अंदर आप देखोगे तो दुनिया के हर विकसित देशों के अंदर भी भारत के नौजवान विद्यार्थियों का ही योगदान है। देशे निवेशं प्रवर्धयितुं नवदिल्ल्याम् अखिल भारतीयोद्योग वाणिज्य मन्त्री सम्मेलनस्य आयोजनं सञ्जातम्, यस्य अध्यक्षतां केन्द्रीय वाणिज्योद्योग मन्त्री पीयूष गोयलः अकरोत्। सम्मेलने देशस्य उद्यमिनः निवेशकाः च भागं गृहीतवन्तः। तत्र च तैः वाणिज्योद्योगार्थिकविकाससम्बद्धाः महत्त्वपूर्णविषयाः विस्तरेण चर्चितं गताः। एतत् सम्मेलनं सम्बोधयन् केन्द्रीय मन्त्री पीयूष गोयलः तावत् अवदत् यत् यदि वयं प्रतिस्पर्धायाः सहयोगस्य च मन्त्रेण सह अग्रे गच्छामः तर्हि देशस्य प्रगत्यर्थं महत्त्वपूर्णां भूमिकां निर्वोढुं शक्नुमः इति। तेलंगाना राज्यस्य भद्राद्री कोठागुडेम इत्याख्ये जनपदे ह्यः आरक्षिदलेन संघर्षे हि जाते 6 माओवादिनः मारिताः। छत्तीसगढ़ राज्यस्य सीमा समीपे काराकागुडेम इत्यस्य मण्डलस्य रघुनाथपलेम इत्यस्य क्षेत्रस्य समीपे हि एषा घटना सञ्जाता। तेलंगाना राज्यस्य केचन शीर्षस्थाः माओवादिनेतारः अपि मारितेषु जनेषु सन्ति इति कथ्यते। वनक्षेत्रे यदा आरक्षिदलम् अन्वेषणकर्मणि प्रवृत्तमासीत् तदा एषः संघर्षः अभवत्, यत्र आरक्षिदलस्य 2 भटौ अपि गोलिकाभिः आहतौ जातौ। गत दशाधिकवर्षेषु निरन्तरम् आरक्षिदलीय सफलप्रयत्नानां कारणात् तेलंगाना राज्ये वामपन्थोत्थापितः उग्रवादः निर्मूलितप्रायः एव, परन्तु छत्तीसगढ़ महाराष्ट्र राज्ययोः सीमावर्ती क्षेत्रेषु साम्प्रतमपि माओवादिनः सन्ति एव इति आरक्षिदलेन संसूचितम्। यूक्रेन देशेन सह शान्तिवार्ता विषये रशिया देशस्य राष्ट्रपतिः व्लादिमीर् पुतिन् इत्यसौ विशिष्टमेव वक्तव्यं सर्वसमक्षं पुरस्कृतवान्। तेन उक्तं यत् चीन, भारत, ब्राजील देशाः एव यूक्रेन देशेन सह रशिया देशस्य सम्भाव्य शान्तिवार्ताक्रमे मध्यस्थभूमिकां निभालयितुं शक्नुवन्ति इति। पुतिन् वित्येतेन हि उक्तं यत् रशिया यूक्रेन देशद्वयगतस्य युद्धस्य आरम्भिकसप्ताहेषु इस्ताम्बुल् नगरे देशद्वयमध्ये प्रारम्भिकं सहमतिपत्रम् अनुष्ठितम् अभवत्। यद्यपि सहमतिपत्रमेतत् कदापि कार्यान्वितं न अभवत् तथापि द्वयोः देशयोः शान्तिवार्तायाः आधारः भवितुम् अर्हति एव। ज्ञातव्यमस्ति यत् रशिया यूक्रेन देशयोः मध्ये जायमानस्य युद्धस्य वर्षद्वयतः अपि अधिकसमयः व्यतीतः। गतमासे अपि यूक्रेन देशस्य प्रवासावधौ प्रधानमन्त्री मोदी शान्तिसमाह्वानार्थं भारतस्य सन्नद्धता विषयं प्रख्यापितवान् आसीत्। एतद्धि वार्तासंस्करणं सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।